कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् कर्मणः सुकृतस्य आहुः सात्विकं निर्मलं फलम् रजसः तु फलम् दुःखम् अज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः कर्मणः सुकृतस्याहुः निर्मलं फलम् सात्विकम् निर्मलं फलम् रजसस्तु फलम् दुःखम् रजसस्तु फलं दुःखम् अज्ञानन्तमसः फलम् अज्ञानन्तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखमज्ञानन्तमसः फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम्